ॐ दुर्गाय नमः। अथ दुर्गासूक्तम्। ॐ जातवेदसे सुनवाम सोममराति यथा निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन् दुरितात्यग्निः। त्वामग्निवर्णां तवसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मात् स्वस्ति विरति दुर्गाणि विश्वा। पूश्च पृथ्वी बहुला न उर्वी भवा तोकाय तनयाय शय्यो। विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननाव अतिधुरितातिपर्षि। अग्ने अत्रिवन्मनसा गृहाणो अस्माकं बौद्ध्यविता तनूनां। ऋतनाजितगुं सहमानमुग्रमग्निगुम् उवेव परमा सतस्तात्। स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरिताद्धिनिः। रत्नाशिकमीड्यो अध्वरेषु सनाश्च वोता नव्यश्च सत्सि। स्वाञ्च अग्ने तनुवं पिप्रयस्व स्मभ्यञ्च सौभगमायजस्वाः। गोभिर्जुष्टो मयुजोनिषि ततवेन्द्र विष्णुरनुसञ्चरेमः। नाकस्य पृष्ठमपि संवसानो वैष्णवीं ह्यलोकमार्दयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। अथ दुर्गासूक्तं सम्पूर्णम्।